श्री परमात्मने नमः अथ ध्यानम् ॐ पार्थाय प्रतिबोधितं भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनी मम्बत्वा मनुसन्दधामि भगवद्गीते भवद्वेषिणीं नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्रम् एन त्वया भारततैलपु प्रज्वालितो पारिजाताय प्रपन्नपारिजाताय त्रोत्रवेत्रैकपाणयै ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुदेवसुतं देवं कंसचानूरमनदनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु भीष्मद्रोणतटा जयद्रथजला गान्धारलीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावरतिनी सोत्तीर्णा खलु पाण्डवैरणनदीकैवर्तककेशवः ज सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानकेसरं हरिकथासम्बोधनाबोधितं लोके सज्जन् षट्पदैर्हर हे पीयमानं मुदा भूयात् भारतपङ्कजं कलिमलप्रध्वंशि न श्रेयसे मूकं करोति यत्कृपातमहं वन्दे परमानन्दमाधवम्